अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहानामलङ्क्रियाम् अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपते वसिष्ठानुमताचारं शाक्तानन्तमतानुगां कौसल्या गर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणां चन्द्रकान्ताननाम्बोजं चन्द्रबिम्बोपमाननां मत्तमादङ्कगमनं मत्तहंसवधूगदां चन्दनाद्रभुजामध्यं कुङ्कुमाद्रकुचस्थलीं चापालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपातप्रसादिकां कालमेघनिभां रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्त्रवस्त्रभूषणाम् अनुक्षणं कडाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्य सदृशाकारौ त्रैलोक्यगृहदम्पती अन्योन्य सदृशाकारौ त्रैलोक्यगृहदम्पती इमायुवां प्रणम्याहं भजाम्यद्य कृतार्थताम् अनेन स्तौति स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्य सम्पदः सकलार्थद एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृत हनुमत पुण्यं स्तोत्रं सद्यो विमुक्तिदं यः पठेत् प्रातरुत्थाय सर्वान् कामानवाप्नुयात् इति हनुमत्कृतसीता श्रीराम श्री सीताराम।